श्रीगणेशाय नमः। अथ श्री नवनाग स्तोत्र। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेष्वापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खस् अष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागशान्ति स्तोत्र। आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे। शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे। अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराट्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः। अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे। पद्मवर्णेन देहेन चारुपद्मायतीक्ष्णः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयं। पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूतविषं घोरं शान्तिमाशु करोतु मे। श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो
ग्रीवायामेकरेखया शङ्खपालः श्रिया दीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पा विहिंसन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। अथ श्री नाग स्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अथ श्री नागराज कवच। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। कवचम् अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरुवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः
तक्षको दक्षिणे पातु नैररित्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। अथ श्री शिव पंचाक्षर स्तोत्र। नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय मंदाकिनी सलिलचंदन चर्चिताय नंदीश्वर प्रमथनाथ महेश्वराय मंदार पुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनाब्जवृंद सूर्याय दक्षाध्वरनाशकाय श्रीनीलकंठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भव गौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय पंचाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीनाग श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री नवनाग स्तोत्र। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेष्वापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खस् अष्टौ नागाः प्रकीर्तिताः यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागशान्ति स्तोत्र। आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा
शान्तिमाशु करोतु मे शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराट्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयं पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूतविषं घोरं शान्तिमाशु करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पा विहिंसन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। अथ श्री नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः
वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा अथ श्री नागराज कवच नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः कवचम् अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा करकोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरुवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैररित्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः अथ श्री शिवपञ्चाक्षर स्तोत्रम् नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते श्रीनाग श्रीशाम्ब सदाशिवार्पणमस्तु अथ श्री नवनाग स्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेष्वापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खस् अष्टौ नागाः प्रकीर्तिताः यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः
भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागशान्ति स्तोत्रम्। आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे। शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे। अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराट्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः। अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे। पद्मवर्णेन देहेन चारुपद्मायतीक्ष्णः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयं। पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूतविषं घोरं शान्तिमाशु करोतु मे। श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे। अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम्। अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः
पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पा विहिंसन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। अथ श्री नाग स्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अथ श्री नागराज कवच। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। कवचम् अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरुवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैररित्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। अथ श्री शिवपञ्चाक्षर स्तोत्र। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय
तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीनाग श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री नवनाग स्तोत्रम्। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेष्वापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खस् अष्टौ नागाः प्रकीर्तिताः यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागशान्ति स्तोत्रम्। आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराट्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः
अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयं पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूतविषं घोरं शान्तिमाशु करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रिया दीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटूपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पा विहिंसन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। अथ श्री नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अथ श्री नागराज कवच। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। कवचम् अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरुवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैररित्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। अथ श्री शिवपञ्चाक्षर स्तोत्रम्। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीनाग श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री नवनाग स्तोत्रम्। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेष्वापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खस् अष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः
सुप्रीताः मम सर्वदा सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागशान्ति स्तोत्रम्। आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराट्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायतीक्ष्णः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयं पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूतविषं घोरं शान्तिमाशु करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पा विहिंसन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। अथ श्री नाग स्तोत्रम्।
ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अथ श्री नागराज कवच। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। कवचम् अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरुवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैररित्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। अथ श्री शिवपञ्चाक्षर स्तोत्रम्। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय
पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय। पंचाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीनाग श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री नवनाग स्तोत्रम्। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेष्वापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खस् अष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागशान्ति स्तोत्रम्। आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे। शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे। अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराट्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः। अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे। पद्मवर्णेन देहेन चारुपद्मायतीक्ष्णः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयं। पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्
भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूतविषं घोरं शान्तिमाशु करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पा विहिंसन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। अथ श्री नाग स्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अथ श्री नागराज कवच। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। कवचम् अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं
वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरुवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैररित्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। अथ श्री शिव पंचाक्षर स्तोत्रम्। नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय मंदाकिनी सलिलचंदन चर्चिताय नंदीश्वर प्रमथनाथ महेश्वराय मंदार पुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय पंचाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीनाग श्रीशाम्ब सदाशिवार्पणमस्तु। अथ श्री नवनाग स्तोत्रम्। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेष्वापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खस् अष्टौ नागाः प्रकीर्तिताः यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा
अथ श्री नागशान्ति स्तोत्रम्। आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागराट्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायतीक्ष्णः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयं पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूतविषं घोरं शान्तिमाशु करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रियादीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेषु नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनात्-श्रवणादपि न तं सर्पा विहिंसन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। अथ श्री नाग स्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः
अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा अथ श्री नागराज कवचम् नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः कवचम् अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरुवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैररित्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः अथ श्री शिवपञ्चाक्षर स्तोत्रम् नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीनाग श्रीशाम्ब सदाशिवार्पणमस्तु।